नाम साहिला अस्मि, अहम अष्टमी कक्षाया छात्रा अस्मि, अहम भगवद गीता गायामि। ध्यायतो विषयान् पुंसः संगस्ते सुपजायते, संगात संजायते काम, कामात क्रोधो विजायते, क्रोधात भवति सम्मोह, सम्मोह स्मृति विभ्रम, स्मृति भ्रंशात बुद्धिनाशो, बुद्धिनाशात प्रणश्यति। राग द्वेष वियुक्तस्तु विषयानिन्द्रियैश्चरणं, आत्मवश्चैर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते, प्रसन्नचेतसो यासु बुद्धिपर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न च युक्तस्य भावना, न च भावयता शान्तिः, अशान्तस्य कुतः सुखम्। आपूर्यमाणम् अचल प्रतिष्ठम् समुद्रमाप प्रविशन्ति यत्वत्, तद्वत् कामा यं प्रविशन्ति सर्वे, सा शान्तिमाप्नोति न काम कामी। धन्यवादः।